आदौ नमस्कारः। सरस्वतीं उक्त्वा रघुवंशस्य मङ्गलमपि पठित्वा अनन्तरम् आरम्भं कुर्मः। अद्यतन सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। वागर्थाविव सम्पृक्तौ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। वयं पञ्चविंशतिं श्लोकान् एतावत्पर्यन्तम् अधीतवन्तः। अद्य 26तमश्लोकादारभ्य करणीयं भवति। 25 श्लोकस्य सारः कः इति किञ्चित् पुनस्मारणं कृत्वा पश्यामः। स्थित्यै दण्डयतः दण्ड्यान् परिणेतुः प्रसूतये अप्यर्थकामौ तस्यास्तां धर्मः एव मनीषिणः। अन्यः मनीषिणः तस्य मनीषिणः अर्थकामौ धर्मः एव आस्ताम्। अर्थः कामः इति पुरुषार्थचतुष्टये काम्यं भवति। धर्मः तु अन्येषां साधनम्, अन्यपुरुषार्थानां साधनं भवति धर्मः। अर्थसाधनाय अपि धर्माचरणम् अपेक्षितं, कामाय अपि तथैव मोक्षाय। भगिनी एकक्षणं भगिनी। एकक्षणम्। तर्हि अर्थः च कामः च इति द्वयोः साधनमेव न धर्मः। वस्तुतः अर्थः अपि कामः अपि च उभयं च अपि तस्य धर्मः एव आस्ताम् इति वदति। कारणं सः सर्वस्मिन्नपि कार्ये तथा धर्मम् आचरति, परार्थाय एव कार्यं करोति, राज्यशासनं निर्लिप्ततया निर्ममत्वेन करोति, ममत्वं नास्ति तस्य। एतैः कारणैः तस्य अर्थकामौ अपि धर्मः एव अभवत् इति कविः वदति। कथम् इत्युक्ते सः दण्ड्यान् दण्डयति, ये पूज्याः सन्ति तान् पूजयति इति पूर्वतनश्लोकेषु अपि दृष्टवन्तः वयम्। अनन्तरं कामविषये सः तस्य परिणयः अपि, विवाहः परिग्रहः अपि प्रसूतये सन्तानोत्पत्तये एव। एवं स्थिते तस्य अर्थकामौ उभौ अपि धर्मः एव इति पूर्वतनश्लोके वयं दृष्टवन्तः। इदानीम् अद्यतनश्लोकः। वयं पूर्वमपि दृष्टवन्तः। आनाकरथवर्धनां नाकपर्यन्तं नाम स्वर्गपर्यन्तम् एते रघुवंशीयाः स्वरथान् नयन्ति स्म। रथेन एव स्वस्यैव रथेन गच्छन्ति। तत्र इन्द्रस्य साहाय्यं विधाय प्रत्यागच्छन्ति। तथैव दिलीपः अपि इन्द्रस्य साहाय्यम् अकरोत् इति वयं दृष्टवन्तः। अग्रेपि द्रक्ष्यामः। सः यदा इन्द्रलोकात् प्रत्यागच्छन् भवति तदा एव नन्दिनी कामधेनुः उपेक्षिता भवति।
तेन तस्य शापः भवति इत्यादिकं वयम् अग्रे पश्यामः। इदानीं परस्परं देवराजस्य द्वयोः सौहार्दं, द्वयोः परस्पर मैत्री कथमासीत् भागं पठामि। दुदोहगांसयज्ञाय निमिषं भगिनि, तत्र 22 श्लोकः एव तत्र द्रष्टुं शक्नोमि। द्रष्टव्यं वा? अस्तु, 22 एव तत्र आगच्छति, 25 अस्तु अस्तु। अहं चिन्तयामि संख्या 26 एव, तत्र संख्या सम्यक् न लिखिता आसीत् तावदेव। 26तमश्लोकः एव एषः। दुदोहगांसयज्ञाय सस्याय मघवाधिवम् तद्विनिमयेनोभौ दधतुर्भुवनत्रयम् इदानीम् एतस्य पदविभागः। श्लोकं पश्यन्तः एव वयं पदविभागं कर्तुं प्रयत्नं कुर्मः, यावत् शक्यं तावत्। एतत् भुवनत्रयं वा द्वयं वा? भुवनत्रयमेव। अग्रे कथम् इति पश्यामः। भुवनत्रयं किल? एवं वा? एकक्षणम्। भुवनद्वयं क्षन्तव्याः। अस्तु, सर्वत्र अनुवर्तनीयं भवति। अस्तु, इदानीम् एतस्य पदच्छेदं कुर्मः। दुदोह गां सह यज्ञाय सम्पद्विनिमयेन दधतुः भुवनद्वयम्। इदानीम् अन्वयक्रमे प्रथमं क्रियापदस्य चयनं। प्रथमवाक्ये क्रियापदम् एकमस्ति, दुदोह इति। दुदोह नाम दोहनम् अकरोत्। लिट्लकारे दोग्धी इति लट्लकार रूपं दोग्धी, दुदोह दोहनम् अकरोत्। सामान्यतया दोग्धी गोपालः गां दोग्धी इति शृणुमः। अत्र गाम् इति पदस्य अपरः एव अर्थः पश्यामः श्लोके। दुदोह इति क्रियापदम्। अस्तु, कः दुदोह? सः दुदोह। सः नाम अत्र राजा दिलीपः। सः राजा दिलीपः दुदोह। सः कां दुदोह? गां दुदोह। काम् अथवा कं? गां। गां दुदोह। गा अत्र गो शब्दः पृथिव्याः पर्यायपदम्। पृथिवीपतिः किल सः, अतः पृथिवीमेव दुदोह इति अर्थः। तद् कथम् इति अर्थे पश्यामः। अस्तु, राजा दिलीपः गां दुदोह। राजा दिलीपः पृथिवीं दुदोह। राजा दिलीपः गां किमर्थं दुदोह? यज्ञाय। राजा दिलीपः यज्ञाय गां दुदोह। अस्तु, एषः एतद् क्रियापदमेव, दुदोह इति क्रियापदं पुनरपि अन्वेति। मघवा अपि दुदोह। मघवा नाम इन्द्रः। मघवा। अस्तु, पुनः द्वितीयः प्रश्नः भवति प्रथमवाक्यस्य एव अन्वये। कः दुदोह? मघवा दुदोह। कां दुदोह? दिवं दुदोह।
दिवं स्वर्गं द्युलोकं दिवं दुदोह। मघवा दिवं किमर्थं दुदोह? सस्याय दुदोह। राजा यज्ञाय गां पृथिवीं दुदोह। इन्द्रः सस्याय सस्यानां वर्धनाय पृथिव्यां वनस्य वर्धनाय स्वर्गं दुदोह इति वाक्यस्य सामान्यार्थः। वाक्ये अन्वयं पश्यामः। सम्पद्विनिमयेन उभौ दधतुः भुवनद्वयम्। दधतुः दधतुः इति क्रियापदम्। दधतुः नाम धारणम् अकुरुताम्, धारणं कृतवन्तौ उभौ। उभौ इति कर्तृपदम्। कौ दधतुः उभौ तौ दिलीपः च इन्द्रः च। दधाति इति पदमस्ति। दधाति धारणपोषणयोः इति अर्थे दधतुः। कौ दधतुः उभौ, उभौ द्वौ अपि। द्वौ किं दधतुः? कस्य धारणं कृतवन्तौ? पृथिव्याः भुवनद्वयं, पृथिव्याः च स्वर्गलोकस्य च इति भुवनद्वयं दधतुः। भुवनत्रयम् अस्ति किल लोके। मध्यलोकः, अनन्तरम् उपरितनलोकाः सर्वमेक, अनन्तरम् अधोलोकाः। तर्हि अत्र भुवनद्वयम्। इन्द्रः स्वर्गलोकं शास्ति, राजा पृथिवीं शास्ति। तर्हि द्वौ अपि भुवनद्वयं दधतुः। द्वौ अपि भुवनद्वयं कथं दधतुः इति केन प्रकारेण इति पृष्टे चेत् सम्पद्विनिमयेन। सम्पदः विनिमयः आदानप्रदानेन। पृथिव्यां यत् सम्पत्, तया सम्पदा यज्ञं कृत्वा राजा देवेभ्यः हविर् ददाति, हविस्। देवाः किं कुर्वन्ति? तेन प्रीताः भूत्वा वृष्टिं वर्षयन्ति। इन्द्रः वृष्टिं करोति। एवं प्रदानम् एव विनिमयः इति अर्थः अत्र। इदानीं वयम् अन्वयः अस्ति किल, तस्य अन्वयरूपं दृष्ट्वा तस्य सरलार्थं पश्यामः। सः यज्ञाय गां दुदोह, मघवा सस्याय दिवं दुदोह इति अध्याहारः पुनः। अनेन प्रकारेण उभौ सम्पद्विनिमयेन भुवनद्वयं दधतुः। द्वयम्। अत्र अन्वयः अस्ति खलु, तत्र पश्यन्तु। सः, कः अर्थः? दिलीपः। सः यज्ञाय, यज्ञः नाम यागः। अग्नौ जुहोति, यज्ञकर्ता अग्नौ जुहोति, हवनं करोति। सः यज्ञः। वेद क्रमेण, वेदोक्तप्रकारेण यज्ञः विधिः क्रियते। तत्र मन्त्राणां पठनं भवति, द्रव्याणां भवति, यज्ञकुण्डस्य निर्माणं भवति, कश्चन विधिः तत्र भवति। तेन विधिना यज्ञः क्रियते। सः यज्ञाय, तादृश यज्ञं कर्तुं राजा किं करोति? करं विदधाति। प्रजासु करं विदधाति, प्रजाभ्यः करं करग्रहणं करोति। तेन करेण एव सः तत्र यज्ञादिकम् आयोजयति। किमर्थं? लोकक्षेमाय एव। पुनः सः यज्ञः बहुगुणितं तेभ्यः फलं ददाति खलु, तदर्थं सः यज्ञान् आयोजयति। सः यज्ञाय गां दुदोह, पृथिवीमेव दुदोह। नाम पृथिव्याः सम्पदः, सम्पदस्ति, वनस्पतिसम्पदस्ति,
तस्याः सम्पदः सदुपयोगं यज्ञकार्यार्थं करोति राजा इति अर्थः। अत्र दुदोह इत्यस्य सः अर्थः। अत्र गां दुदोह इति गोः दोहनं करोति प्रथमतः स्फुरति, किन्तु तथा न। अत्र गाम् इत्युक्ते पृथिवीं दुदोह। एवं राजा करोति। तदा देवानां प्रीणनार्थं खलु यज्ञः क्रियते। तर्हि इन्द्रः प्रीतः सन् किं करोति? वृष्टिं करोति। वृष्टिं, वर्षां, जलं वर्षयति। तद् जलं यदा वर्षयति तदा किं भवति? सस्यानि वर्धन्ते, तृणानि वर्धन्ते, वृक्षाः वर्धन्ते, धान्यानि वर्धन्ते। तेन किं भवति? पृथिवी सस्यशालिनी भवति। अतः एवं अनेन प्रकारेण उभौ अपि, द्वौ अपि, राजा च नरेन्द्रः दिलीपः, देवेन्द्रः इन्द्रः, उभौ अपि सम्पद्विनिमयेन, सम्पदाम् आदानप्रदानेन पृथिव्याः सम्पत्, द्रव्याणि भवन्ति खलु, नद्यः अपि पृथिव्याः सम्पदः एव। अनन्तरं घृतं, यत् हवनाय हवनद्रव्यादिकं सर्वमपि सम्पत्, तत् सर्वं सम्पदपि। अनन्तरं विद्या अपि सम्पत्, वेदस्य अध्ययनं कुर्वन्ति होतारः एते सर्वे। तर्हि ते अपि विद्याधनस्य सदुपयोगं कृत्वा यज्ञं कुर्वन्ति। अतः सम्पदः विनिमयः भवति। पुनः अमृतम् अपि जलस्य एक पर्यायपदम् अमृतम् इति अस्ति। इन्द्रः अमृतं स्वर्गमेव, स्वर्गस्य दोहनं कृत्वा जलम् अमृतं वर्षयति। अमृतमेव जलमेव जीवातुः किल, मनुष्याणां, जीवजन्तूनां, प्राणिनां, सर्वेषां भूतानाम्। अतः तद् सम्पत् भवति, महती सम्पत् भवति। एवम् उभौ अपि सम्पदः विनिमयेन भुवनद्वयं नाम मर्त्यलोकं च स्वर्गलोकं च दधतुः। धारणं कृतवन्तौ, धारणं पोषणं च कृतवन्तौ। धा इति धातुना अर्थद्वयमपि सूच्यते। दुधां धारण पोषणयोः, धारणं च पोषणं च कृतवन्तौ। यज्ञेन देवलोकस्य वर्धनं भवति, देवानां प्रीणनं भवति। तथैव देवाः प्रीताः चेत् वृष्टिं वर्षयन्ति, सर्वविध प्रकृतिसम्पदपि मनुष्येभ्यः यच्छन्ति। एवमिति श्लोकस्य सामान्य अर्थः। अर्थः कः? राजा अर्थान् समाहृत्य, अर्थान् नाम अत्र अर्थः नाम द्रव्यं, द्रव्याणि, अर्थान् समाहृत्य इन्द्रमहोत्सवं कुर्यात् इति बोधयति अस्मभ्यं। राजा अर्थान् समाहृत्य इन्द्रमहोत्सवं कुर्यात्। प्रीणितः, सन्तुष्टः मेघवाहः, मेघवाहः कः? इन्द्रः। मेघवाहः महतीं वृष्टिम् आवहेत् इति दण्डनीतौ अस्ति। वयं श्रुतवन्तः स्याम एतादृश भावस्य भगवद्गीतायाः 3. अध्याये। तस्य किञ्चित् अवलोकनम् इदानीं कुर्मः। श्रीमद्भगवद्गीतायां यज्ञस्य विषये 3. अध्याये बहु उक्तमस्ति। यज्ञस्य विषये, देवानाम् आदरविषये। एवं यज्ञस्य प्रयोजनं किम् इति ब्रह्मा सृष्टिकाले वदति। सः यज्ञाः प्रजाः सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एषवोऽस्त्विष्टकामधुक् करोति। यज्ञः मनुष्याय इष्टम् अभीष्टं ददाति, अभीष्टदायकः भवति यज्ञः। पुरा सृष्टिकर्ता यदा सृष्टिं अकरोत् तदा यज्ञसामग्र्याः सहिताः प्रजाः सृष्टवान्। केवलं मनुष्यान् सृष्टवान् इति न,
मनुष्याणां जीवनाय वेदोक्तप्रकारेण उत्तमजीवनाय यज्ञसामग्रीः अपि सृष्टवान्, द्रव्याणि अपि सृष्टवान्। अतः एव सह यज्ञाः प्रजाः सृष्ट्वा पुरा प्रजापतिः उवाच अनेन, अनेन नाम यज्ञेन, भवन्तः अनेन यज्ञेन प्रसविष्यध्वं नाम वृद्धिं प्राप्नुवन्तु। एषः यज्ञः भवताम् अभीष्टदायकः भवतु, कामधुक् भवतु। कामान् दोग्धी इति कामधुक्, कामान् ददातु एषः यज्ञः भवद्भ्यः इति। यज्ञः नाम द्रव्यैः एव कृतः यज्ञः इति न, ज्ञानयज्ञः भवति। अध्ययनमपि लोककल्याणाय क्रियते चेत् सः यज्ञः एव। अध्ययनम् अध्यापनं सः अपि यज्ञः, ज्ञानयज्ञः इति वदामः। अस्तु, यज्ञस्य क्रमः तत्र उच्यते एकस्मिन् श्लोके। यज्ञः कुतः भवति, यज्ञात् किं भवति इति। अन्नाद् भवन्ति भूतानि पर्जन्यादन्न संभवः, यज्ञात् भवति पर्जन्यः, यज्ञः कर्म समुद्भवः। भवति कर्म, कर्मणः भवति। कर्म नाम द्रव्याणाम् एकत्रीकरणम्, अनन्तरं मन्त्राणाम् उच्चारणं, विधेः सम्यक् पालनम्, एवं सर्वाणि कर्माणि क्रमेण क्रियन्ते चेत् किं भवति, यज्ञः भवति इति वदति अत्र श्लोके श्रीकृष्णः। अन्नात् भूतानि भवन्ति, पर्जन्यात् अन्नं भवति, यज्ञात् पर्जन्यः भवति, यज्ञः इति भवति। अधः क्रमः दर्शितः अस्ति, पश्यन्तु। कर्म, कर्मणः यज्ञः भवति। कर्माणि सम्यक् क्रियन्ते चेदेव यज्ञः भवति। ज्ञानयज्ञे अपि कर्म अपेक्षितं खलु। केनचित् अध्येतव्यम्, अध्यापनीयम्, अन्यैः श्रद्धया श्रोतव्यं, तस्य मननं करणीयं, तत्रापि कर्माणि एव सन्ति। तत्र मनसः कार्यम् अधिकमस्ति। द्रव्य युक्तयज्ञे वस्तूनामपि अपेक्षा भवति इत्येव भेदः, किन्तु सर्वः अपि यज्ञः एव अन्ततो गत्वा। कर्मणः यज्ञः भवति। यज्ञात्, यज्ञः यदा क्रियते तदा किं भवति, ततः यज्ञतः उत्थितः धूमः सर्वम् आकाशे गत्वा पर्जन्यं कुर्वन्ति। मेघं, मेघोत्पादनं भवति। पर्जन्यः नाम मेघः। पर्जन्यात्, पर्जन्यः मेघः यदा वृष्टिं वर्षयति तदा अन्नम् उत्पद्यते भूमौ। तस्मात् अन्नात् वीर्यं भूत्वा भूतानां संभवः भवति, भूतानां जन्म भवति, प्राणिनां, जन्तूनां, मनुष्याणां जन्म भवति। अतः एतदेकं चक्रम्। यज्ञात् कर्मतः यज्ञः, यज्ञतः मेघः, मेघतः अन्नं। नाम मेघतः अन्नम् इत्युक्ते यदा मेघाः आकाशे भवन्ति, आत्मानः तद् सूक्ष्मशरीरं तत् मेघे भवति। तद् वृष्टिजलेन सह भूमौ पतति। भूमौ पतित्वा अन्ने प्रविशति। अन्नं प्रविश्य पुनः पुरुषस्य शरीरे, मनुष्ये प्रविशति। मनुष्यस्य भवति, तदा गच्छति। पुनः ततः शिशोः वा शिशो। नमस्ते भगिनी, नमस्कारः। श्रूयते वा? अस्तु, भवती स्क्रीन् शेर् करोति वा? अस्तु, समीचीनम्। तथैव अयं श्लोकः यं भावं प्रकटयति यत् परस्परविनिमयेन
भुवनद्वयमपि भुवनद्वयस्य अपि धारणपोषणं तथैव गीताश्लोकः भवन्तः श्रुतवन्तः स्युः देवान् भावयतानेन ते देवा भावयन्तु मः परस्परं भावयन्तः श्रेयः परमम् अवाप्स्यथ देवान् भावयन्तु भावयन्तु नाम आद्रियन्ताम् आदरं कुर्वन्तु तेषां पूजनं कुर्वन्तु देवान् भावयता अनेन ते देवाः युष्मान् भावयन्तु ते देवाः अपि युष्मान् अनुगृह्णन्तु युष्माकम् आदरं कुर्वन्तु एवं परस्परं भावयन्तः श्रेयः परम् अवाप्स्यथ भवन्तः अपि श्रेयः प्राप्स्यन्ति देवाः अपि श्रेयः प्राप्स्यन्ति इति भगवान् वदति गीताश्लोके ते देवाः किं कुर्वन्ति तर्हि फलदातारः इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः यज्ञेन पूजिताः यज्ञेन सत्कृताः यज्ञेन आदृताः देवाः इष्टान् भोगान् यच्छन्ति इष्टान् यदभीष्टमस्ति तत् वो युष्मभ्यं देवाः दास्यन्ते इति भगवान् श्रीकृष्णः गीतायां वदति समानभावः अस्मिन् श्लोके अत्र भावः उक्तः अस्ति मानवाः देवान् यागादिना प्रीणयन्तु तोषयन्तु देवाः मानवान् वृष्ट्यादिभिः तोषयन्तु एवं परस्परं सम्पदाम् आदानप्रदानेन भूलोकः देवलोकः च इति उभौ अपि संवर्धेताम् लोकद्वयस्य अपि संवर्धनं भवतु इति अर्थः एकवारं श्लोकस्य पारायणं कुर्मः सर्वे अपि मिलित्वा कुर्मः स्क्रीन् पश्यन्तः दुदोहगां स यज्ञाय सस्याय मघवादिवम् सम्पद्विनिमयेनोभौ धतुर्भुवनद्वयम् इदानीं 27तमः श्लोकः I can't see screen. पश्यामः वा न किलानुययुस्तस्य राजानो रक्षितुर्यशः पुनः एकवारं पठामि न किलानुययुस्तस्य जानो रक्षितुर्यशः अजानो रक्षितुर्यशः आवृत्ता यत्परस्वेभ्यः व्यावृत्ता यत्परस्वेभ्यः भूतस्तरता स्थिता ऋतौ तस्करता स्थिता अनुवर्तयामः 27 श्लोकः श्लोकं पठामि भवन्तः अनुवदन्तु न किलानुययुस्तस्य राजानो रक्षितुर्यशः यत्परस्वेभ्यः व्यावृत्ता यत्परस्वेभ्यः स्थिता ऋतौ तस्करता स्थिता पदच्छेदः एवमस्ति न किल
अनुययुः तस्य राजानः रक्षितुः यशः व्यावृत्ताः यत् परस्वेभ्यः श्रुतौ तस्करता स्थिता व्यावृत्ता एव क्षम्यतां मया दोषेण उक्तं व्यावृत्ता यत् परस्वेभ्यः श्रुतौ तस्करता स्थिता। अस्तु अत्र क्रियापदं किं भवति अनुययुः इति क्रियापदमस्ति। ययुः याति इति पदस्य क्रियापदस्य लिट्लकाररूपं या धातुः अनुययुः अनुयाति अनुयान्ति स्म न नकारात् निषेधात्मकं यदा भवति सर्वदा क्रियया सह अन्वेति न अनुययुः न अनुययुः किल इति प्रथमं न अनुययुः के न अनुययुः के न अनुगतवन्तः तम् अनुसृतवन्तः राजानः अन्यराजानः राजानः न अनुययुः। राजानः किं न अनुययुः तस्य अनुगमनम् अनुसरणं न कृतवन्तः यशः न अनुययुः दिलीपस्य कीर्तिं न अनुसृतवन्तः यशः न अनुययुः। तस्य नाम रक्षितुः दिलीपस्य रक्षितुः तस्य दिलीपस्य अन्यराजानः यशः कीर्तिं न अनुययुः यत् यस्मात् स्थिता इति द्वितीयवाक्ये द्वितीयपङ्क्तौ स्थिता अस्ति इति क्रिया। का स्थिता तस्करता स्थिता अस्ति। तस्करता नाम चौर्यं तस्करता स्थिता कीदृशी सती स्थिता व्यावृत्ता सती सा तस्करता स्थिता अस्ति। व्यावृत्ता निवृत्ता ततः आगता प्रत्यागता निवृत्ता निवर्तनम् इत्युक्ते कुतश्चित् आगमनं किल प्रत्यागमनं कुतः सा तस्करता निवृत्ता परस्वेभ्यः व्यावृत्ता स्थिता अस्ति। अस्य यद्यपि श्रवणे किञ्चित् क्लिष्टः इव भाति अर्थः जटिलः इव किन्तु यदा वयम् अर्थम् अवलोकयामः तदा अवगच्छामः। राजानः अन्यराजानः दिलीपस्य यशः अनुकर्तुम् अथवा अनुसर्तुं प्रयत्नमेव न स्पर्धाम् एव न कृतवन्तः। यत् प्राप्तुं शक्यते इति विश्वासः भवति चेदेव किल स्पर्धन्ते जनाः। यत्र प्रवृत्तिरेव नास्ति अथवा यत् कर्तुम् अशक्यम् इति चिन्त्यते तत्र स्पर्धा वा तत्र प्राप्तुं प्रयत्नान् वा जनाः न कुर्वन्ति एव। एवं सति अन्यराजानः दिलीपसदृशं यद् यशः अस्ति तादृश यशसः प्राप्तौ प्रयत्नमेव न कृतवन्तः इति अस्ति। अतः एवं सति दिलीपस्य राज्ये चौर्यं न आसीदेव चौर्यमेव न आसीत्। कोऽपि अन्यस्य परस्य धनं न चोरयति। अत्र परस्वेभ्यः इति एकपदमस्ति। स्वम् इत्युक्ते धनं स्वं परस्वेभ्यः परधनेभ्यः व्यावृत्ता भूत्वा प्रत्यागता सती तस्करता चौर्यं केवलं पदस्तरे तिष्ठति। तस्करता इति एकपदं ध्वनिना एव अस्ति स्वरूपतः नास्ति इति अर्थः। यथा नाममात्रम् अस्ति इति वदामः किल तथा तस्करता चौर्यम् इति कार्यं न दृश्यते। चौर्यम् इति
किमपि एकपदमस्ति इति जनाः तावदेव जानन्ति दिलीपस्य राज्ये। एवमस्ति। राजानः रक्षितुः तस्य दिलीपस्य यशः न अनुसृतवन्तः, न अनुकृतवन्तः। तस्य विषये अहमपि एतादृशं यशः प्राप्नुयाम् इति स्वप्नं न दृष्टवन्तः, तस्य अनुकरणं न कृतवन्तः। तादृशं यशः प्राप्तुं ते अपि स्पर्धां न कृतवन्तः। कारणं किं? दिलीपः दण्डनीतौ बहु श्रेष्ठः आसीत्, पूज्यान् सम्यक् सत्करोति स्म, जनान् शिक्षयति। वयं दृष्टवन्तः सः प्रजाः स्वपुत्रवत् पालयति स्म। अतः तस्मिन् राज्ये पितरः जन्मदातारः एव आसन्। अन्यत् रक्षणं, भरणं, पोषणं, शिक्षणम् एतानि यानि कार्याणि भवन्ति, पितुः दायित्वानि भवन्ति, तानि दायित्वानि राजा स्वयं निर्वहति स्म इति वयं पूर्वस्मिन् कस्मिंश्चित् श्लोके दृष्टवन्तः खलु। एवं सति राजा दिलीपः प्रजाः सम्यक् अशिक्षयत्। सः ताः प्रजाः सम्यक् रक्षणमपि अरक्षत् च, तासां रक्षणमपि कृतवान् सः। तस्करादीन् दण्ड्यान् सः अदण्डयत्। तस्करः नाम चोरः, तस्करता नाम चौर्यम्। तस्करादीन् चोरान् सः किं कृतवान्? अदण्डयत्। सम्यक् दण्डनीतिं सः पालयति स्म। अतः एव राज्ये सज्जनाः भयमुक्ताः सन्तः किं कुर्वन्ति? स्वकर्मसु प्रवर्तन्ते। यदि राज्ये धर्मशासनं, न्यायशासनं न भवति तर्हि सज्जनाः भीताः भवन्ति, स्वकर्मतः निवृत्ताः भवन्ति। किन्तु दिलीपस्य राज्ये तथा न। सज्जनाः भयमुक्ताः कर्मसु प्रवर्तन्ते, दुष्टाः एव दण्डभयात् अपराधात् निवर्तन्ते स्म। अतः एव स्वपरस्वेभ्यः व्यावृत्ता तस्करता, चौर्यमेव न भवति इति अर्थः। दण्डभयात् अपराधेभ्यः निवर्तन्ते स्म चोराः। अनेन राज्ञः यशः अतुल्यम् आसीत्। कः वा नृपः एतादृशेन सुशासकेन स्पर्धितुं प्रभवति? कः वा एतेन सह स्पर्धां कुर्यात्? अन्ये नृपाः दिलीपस्य अनुकरणं न कुर्वन् तत्तुल्यां कीर्तिं न प्राप्तवन्तः इत्येव अर्थः। तत्र न अनुकृतवन्तः इत्युक्ते तस्य स्तरं कोऽपि प्राप्तुं न शक्तवान् इति एव अर्थः। तस्करता अर्थात् परधन अपहरणरूपं यत् कर्म अस्ति तत् कर्म यथार्थतः अदृश्यतां प्राप्तमस्ति। तत् पदं केवलं ध्वनिमात्रे स्थितम्। परस्वेभ्यो व्यावृत्ता तस्करता श्रुतौ एव स्थिता इति पश्यामः किल। श्रुतौ नाम श्रवणाय एव तद् ज्ञातं, न तु तादृशघटनाः तत्र सम्भवन्ति। तस्मिन् राज्ये चौर्यादिकघटनाः न दृश्यन्ते, न वा भवन्ति, न सम्भवन्ति एताः घटनाः। किन्तु चौर्यम् इति एकपदमस्ति इति मात्रमेव जनाः जानन्ति इति एव अर्थः तत्र। एतस्य श्लोकस्य भावः एवम् आसीत्। पुनः अपि श्लोकं पठामः सर्वे अपि मिलित्वा सम्भूय। न किलानुययुस्तस्य राजानो रक्षितुर्यशः व्यावृत्ता यत्परस्वेभ्यः श्रुतौ तस्करता स्थिता। तृतीयं श्लोकम् 28 श्लोकः। अद्य किञ्चित् बहु मध्ये मध्ये विघ्नाः आसन् इति कारणेन किञ्चित् वेगः अवरुद्धः अस्ति। अतः श्लोकत्रयम् एव अद्य पठितुं शक्नुमः। तृतीयं श्लोकं पठामः। 28। एषः श्लोकः रसकरः श्लोकः। अत्र कविः बहु सुन्दर
द्वान्तेन द्वेष्योऽपि सम्मतः शिष्टः तस्यार्थस्य यथौषधम् त्याज्यो दुष्टः प्रियोऽप्यासीत् त्याज्यो दुष्टः प्रियोऽप्यासीत् दुलीवोरगक्षता पुनरपठामि द्वेष्योऽपि सम्मतः शिष्टः द्वेष्योऽपि विसम्मतः सृष्टः औषधम् तस्यार्थस्य औषधम् तस्य यथौषधम् अद्यो दुष्टप्रियोऽप्यासीत् त्याज्यो दुष्टप्रियोऽप्यासीत् दुलीवोरगक्षता वीरो गक्षथा दिलीपस्य रागद्वेषः इति भावः एव न आसीत् यस्य रागद्वेषौ न भवतः सः सर्वमपि तुल्यभावेन समत्वदृष्ट्या द्रष्टुं पारयति तस्य मनः पक्वं भवति सः रागद्वेषे यः जनः पतति सः सर्वदा किं करोति कदाचित् तस्य अवगमनं तस्य मतिभ्रमः भवति किन्तु दिलीपस्य विषये तथा न तस्य कः बन्धुः इत्युक्ते यः अन्येषां हितं करोति सः बन्धुः कः बन्धुः अबन्धुः इत्युक्ते यः अन्येषाम् अहितं करोति सः एव द्वेष्यः तस्य मम एषः मम मित्रं अतः सः दोषं करोति चेदपि अहं तस्य अहं क्षमां ददामि अन्यः कश्चन शत्रुः किन्तु समर्थः उत्तमः तथापि तस्मिन् द्वेषभावं करोमि इति न अत्र सः एव अर्थः अत्र प्रकटितः भवति पदच्छेदः कः द्वेष्यः अपि सम्मतः शिष्टः तस्य आर्तस्य यथा औषधं त्याज्यः दुष्टः प्रियः अपि आसीत् अंगुली इव उरगक्षता अन्वयः एवं भवति प्रथमपङ्क्तेः अन्वयः शिष्टः द्वेष्यः अपि यथा आर्तस्य औषधं सम्मतः आसीत् दुष्टः प्रियः अपि उरगक्षता अंगुली इव त्याज्यः आसीत् शिष्टः नाम सज्जनः सम्यक् शिक्षां यः प्राप्तवान् सद्विद्या सम्पन्नः शिष्टः सद्विद्या सम्पन्नः शिष्टः शत्रुः चेदपि द्वेष्यः चेदपि शत्रुपक्षे अस्ति अथवा अस्य समीप निकटजनः न आसीत् चेदपि शिष्टः तस्य सम्मतः आसीत् द्वेष्यः चेदपि कथं कश्चित् मनुष्यः औषधं सेवते किमर्थम् औषधं सेवते औषधं तु कटु अस्ति औषधं तु तिक्तम् अस्ति तद् कथं स्वादु न भवति चेत् हिताय भवति किल अतः सेवते तथा यथा ज्वरपीडितस्य आर्तः नाम ज्वरपीडितः रोगपीडितः रुग्णः रुग्णस्य यथा औषधं सम्मतं भवति अनिष्टः अपि अप्रियः अपि जनः शिष्टः अप्रियः इत्युक्ते यत् येन सह भवितुं मनः कामयते तस्मिन् उत्तमगुणाः भवन्ति वा न वा कैश्चित् जनानां मैत्री भवति
तद् पूर्वतन वासनाकारणेन अपि भवति किल, पूर्वजन्मनः संस्काराः वासनाः। अतः एव लोके वयं पश्यामः अधमजनस्य दोषानपि केचन जनाः समर्थयन्ति। यदि सः जनः मित्रम् अथवा बन्धुः, किन्तु उत्तमस्य गुणान् अपि निन्दन्ति यदि सः शत्रुः। तत्सर्वं रागद्वेषकारणेन एव भवति। एषः मम मित्रम्, अस्मिन् मम प्रीतिः, अतः अस्य दोषान् अपि अहं गुणवत् पश्यामि। अन्यः मम शत्रुः, तस्मिन् विद्यमानगुणान् अपि अहं दोषवत् पश्यामि। तदेव असूयागुणः इति अस्ति। असूया न आसीत् दिलीपस्य। भगवान् श्रीकृष्ण अपि अर्जुनम् अनसूयः इति आह्वयति, सम्बोधयति गीतायां। यस्य असूयागुणः भवति सः असूया नाम गुणे अपि दोषदर्शनम्। अत्र दिलीपः तथा न करोति, असूयां न करोति। शिष्टः मनुष्यः सः अप्रियः चेदपि, द्वेष्यः चेदपि, इत्युक्ते द्वेषं कर्तुं योग्यः चेदपि, अप्रियः चेदपि, आर्तस्य रोगपीडितस्य यथा औषधं हिताय अस्ति इति कारणेन यथा सेव्यते, आर्तस्य औषधमिव अङ्गीकृतं भवति, सम्मतः भवति। तथैव दुष्टः जनः प्रियः चेदपि, चिन्तयतु राज्ञः पुत्रः एव दुष्टः किल इति चिन्तयतु। यथा सगरपुत्रः आसीत्, सगरस्य पुत्रः आसीत्, सगरमहाराजस्य पुत्रः, वयं सर्वे अपि पठितवन्तः श्रुतवन्तः स्याम। तस्य नाम अपि प्रवेशपाठे अस्ति। सगरस्य पुत्रः महादुष्टः आसीत्। अनन्तरं राजा तं देशतः बहिः प्रेषितवान् किल। सः पुत्रः बालान् नद्यां क्षिपति, दौष्ट्यकार्याणि करोति। प्रियः किल पुत्रः, किन्तु यदि सः दुष्टः तं दूरीकरोति, तं देशात् प्रेषयति। कथं? यथा कश्चन मनुष्यः, तस्य अङ्गुली सर्पदष्टा अभवत् इति चिन्तयतु। अङ्गुलीं सर्पः अङ्गुलीं दष्टवान्, तर्हि सः किं करोति? अङ्गुलीमेव कर्तयति, निज अङ्गुली एव, किन्तु ताम् अङ्गुलीं सः निर्दाक्षिण्यं कर्तयति। कारणं किं? प्राणाः रक्षणीयाः खलु। अतः उरगक्षता, उरगेण दष्टा अङ्गुली या अस्ति सा यथा त्याज्या भवति, तथैव दुष्टः जनः प्रियः चेदपि त्याज्यः भवति दिलीपस्य। शिष्टः जनः द्वेष्यः चेदपि अङ्गीकृतः भवति, सम्मतः भवति इति एव अस्य अर्थः। तस्य शिष्टः एव बन्धुः, दुष्टः एव शत्रुः इति अर्थः। यथा बुद्धिमान् देहस्य हिताय अप्रियम् औषधं सेवते, किन्तु प्रियां निजाङ्गुलीमपि छिनत्ति यदि सा सर्पदष्टा भवति। अस्मिन् विषये वयं सगरमहाराजस्य कथामेव स्मर्तुं शक्नुमः। स्वपुत्रमेव सः प्रेषितवान्, कारणं प्रियः पुत्रः एव, किन्तु अन्येषाम् अहितम् आचरति, अतः तं देशात् बहिः प्रेषितवान्। किन्तु चिन्तयतु, कश्चन अप्रियः जनः, तस्य निकटबन्धुः अपि नास्ति, मित्रमपि नास्ति, कदाचित् अप्रियः एव स्यात्, किन्तु सः राज्यस्य हिते कार्यं करोति चेत् तं सः समीपम् आनयति, कार्ये योजयति, राष्ट्रहिताय तं योजयति इति एव अर्थः। एतस्य अस्तु, श्लोकस्य पठनं कुर्मः। द्वेष्योऽपि सम्मतस्तिष्ठः तस्यार्थस्य यथौषधम् त्याज्यो दुष्टः प्रियो त्याज्ति अंगुरोगता।
अद्यतन श्लोकत्रयस्य अपि एकवारं पठनं कुर्मः, अनन्तरं समापनम्। षड्विंशतिः श्लोकः। दुदोहगां सयज्ञाय शिवं संवद्विनिमयेनोभौ दददुर्भुवनद्वयम् न किलानुययुस्तस्य अनुरक्षितुर्यशः व्यावृत्ता यत्परस्वेभ्यः श्रुतौ तस्करता स्थिताम् द्वेष्योऽपि सम्मतः शिष्टः तस्यार्थस्य यथौषधम् त्याज्यो दुष्टप्रियोऽप्यासीत् अङ्गुलीयुक्तोरगच्छता। अनेन श्लोकेन वयम् अद्यतनं वर्गं समापयामः। शान्तिमन्त्रं सर्वे अपि वदामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। शान्तिः शान्तिः शान्तिः।